स्थानि धर्माणि विद्वान्यासन् तेहनाकं महिमानसजन्त यत्र पूर्वे साध्यासन्ति देवाः अभ्यस्तं पृथिव्याहमेर्वृषिः स्वान्नतं देव आधिपत्यं देवताभ्यो नमः ये द्रुहमेति ये अस्तन्नतं देव आधिपत्यं देवताभ्यो नमः अदोन्नतं देव ब्राह्मणोऽस्य मुखमासीतु बाहुराजवतः ऊरुदस्य द्वैशपभ्यागं शूद्रोजातहं चक्षुसूर्य अजावयः अदोन्नतं देव आधिपत्यं देवताभ्यो नमः अदोक्षन्नतं देव आधिपत्यं देवताभ्यो नमः अदोक्षेन्नम् देवायध्यज्ञं तन्वानतः वसन्तो आशिषदाज्यं ग्रीष्मयुध्मशरद्दवे सप्ता आशासन्वरीदयः त्रिसप्तश्रमितकृताः देवायध्यज्ञं तन्वानतः वसन्तो आशिषदाज्यं ग्रीष्मयुध्मशरद्दवे सप्ताः आशासन्वरीदयः तेन देवा ऐजन्तसाध्यावृजच्चे तस्माद्भिराळजायितः विराजो अधिपुरुषः स जातो वच्चरिचः पश्चार्ध्वमे मधुपुरः यत्पुरुषं विदधुः तदाव्यकल्पयन्नो वेदाहमेतम् पुरुषं महान्तं आदित्यवर्णं तमसुस्तु बारे सर्वाणि रूपाणि विचित्रधीरः नामानि कृत्वा विधन्यदास्ते दाता परस्ताज्झमुजा जहार चक्र प्रविद्धान् रयेचनास्रः रवेपं विद्वानं मृतः भवति नान्यपन्धायनाय विद्यते देवायध्यज्ञं तन्वानतः वसन्तो आशिषदाज्यं ग्रीष्मयुध्मशरद्दवे सप्ता आशासन्वरीदयः त्रिसप्तश्रमितकृताः देवायध्यज्ञं तन्वानतः वसन्तो आशिषदाज्यं ग्रीष्मयुध्मशरद्दवे सप्ताः आशासन्वरीदयः तेन देवा ऐजन्तसाध्यावृजच्चे तस्माद्भिराळजायितः विराजो अधिपुरुषः स जातो वच्चरिचः पश्चार्ध्वमे मधुपुरः यत्पुरुषं विदधुः तदाव्यकल्पयन्नो वेदाहमेतम् पुरुषं महान्तं आदित्यवर्णं तमसुस्तु बारे सर्वाणि रूपाणि विचित्रधीरः नामानि कृत्वा विधन्यदास्ते दाता परस्ताज्झमुजा जहार चक्र प्रविद्धान् रयेचनास्रः रवेपं विद्वानं मृतः भवति नान्यपन्धायनाय विद्यते तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातिपेयं शन्नोः अस्तूर्तिपदेः चञ्चतुष्पदिः ॐ शान्तिः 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 अस्तु भगवान् देवताभ्यो नमः हिरण्यवर्णां हरणीं सुवर्णरजितस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीर्जातवेदवः महोहवाजा मनोजवं मारुतुल्यभेगं जितेन्द्रियं बुद्धिमतं वरिष्ठां भातात्मजं भानरेघुं सम्भवानीं श्रीरामधूतं शिरसं नमाम्यहम् अस्तु भगवान् देवताभ्यो नमः ॐ सहस्रशीर्षा पुरुषाः सहस्राक्षा सहस्रपातः तपोमिं विश्वतो वृत्वा अत्यदेष्टदशाङ्गुलं पुरुषायेवेदघुं सर्वं यद्भूतं यत्सभव्यम् उदामृतत्वशेषानः यदन्नेनातिरोहते एतावानस्य महिमा अतो ध्याया घोच पुरुषः पादोषः भवात्मनः ततो विश्वं झक्रामतुः शासनानशने अभि तस्माद्भिराळजायितः विराजो वदिपुरुषः स जातो वच्चरीच्यतः पश्चार्ध्वमे मधुपुरः यत्पुरुषं विदधुः कददा विकल्पयन्नो मुखं किमशको बाहु कावोर्पादोच्यते ऊरोतस्य द्वैष्य पभ्यागं शूद्रोजातहं चक्षुसूर्य अजावयः देवाः यद्यज्ञं तन्वानतः वसन्तो आशिषदाज्यं ग्रीष्मयुध्मशरद्दविः सप्ताः शासन्वरीदयः त्रिसप्तश्रमितकृताः देवाः यद्यज्ञं तन्वानतः वसन्तो आशिषदाज्यं ग्रीष्मयुध्म